नमो नमः शम्भवे च शम्भवे नमो नमः शम्भवे च शम्भवे शम्भवे च मयो भवे मयो भवे च शम्भवे शम्भवे च मयो भवे शम्भव इति शम्भवे मयो भवे च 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 मयो भवे मयो भवे च नमो नमश्च मयो भवे च नमः मयो भवयति मयः भवे च नमो नमश्च नमः शङ्कराय शङ्कराय नमश्च नमः शङ्कराय नमः शङ्कराय शङ्कराय नमो नमः शङ्कराय च शङ्कराय नमो नमः शङ्कराय च शङ्कराय च शङ्कराय शङ्कराय च मयस्कराय मयस्कराय च शङ्कराय शङ्कराय च मयस्कराय शङ्करायेति शङ्कराय च मयस्कराय मयस्कराय च मयस्कराय च मयस्कराय च मयस्कराय च मयस्कराय च मयस्कराय मयस्कराय च नमो नमश्च मयस्कराय मयस्कराय च नमः मयस्करायेति मयः कराय नमो नमश्च नमः शिवाय शिवाय नमश्च नमः शिवाय नमः शिवाय शिवाय नमो नमः शिवाय च शिवाय नमो नमः शिवाय च शिवाय च शिवाय शिवाय च शिवतराय शिवतराय च शिवाय शिवाय च शिवतराय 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 च शिवतराय च शिवतराय च शिवतराय च शिवतराय च शिवतराय शिवतराय च नमो नमश्च शिवतराय शिवतराय च नमः शिवतरायेति शिवा तराय नमो नमस्ते नमस्तीर्थ्याय तीर्थ्याय नमस्ते नमस्तीर्थ्याय पूर्वदिग्भागे यामहे सुगन्धिं पुष्टिवर्धनोर्वारुकमेव बन्धनान् मृत्योर्भुक्षे यमामृतात् अग्निर्वसुचिर्भव आदित्यैव तेजो भव विष्णुवः श्रीमान् भव ब्रह्मायुरायुर्भव धान्यं धनं पशुं बहुपुत्रलाभं शतसंवत्सरं दीर्घमायुः